ఓం నమో భగవతే వాసుదేవాయ ఓం శ్రీకృష్ణాయ పరమాత్మనే నమ శ్రీకృష్ణుడు నోటి నుండి ఆవిర్భవించిన గీతకు జయము జయము సర్వలోకాలకు తల్లి అయిన గీతకు జయము జయము దైవీ సంపత్తు చేత పవిత్రతను కలిగించే గీతకు జయము జయము విశ్వశాంతి కోసమై జన్మించిన గీతకు జయము జయము ఎస్మాధర్మమయీ గీత సర్వజ్ఞాన ప్రయోజిక సర్వశాస్త్రమయీ గీత తస్మాత్ గీత విశిష్య అంటే గీత ధర్మంతో నిండి ఉంది గీత సమస్త జ్ఞానాన్ని కలిగిస్తుంది గీత సర్వశాస్త్రాలతోనూ నిండి ఉంది అందువల్ల గీత ఎంతో విశిష్టమైనది అని అర్థం ఓం శ్రీ పరమాత్మనే నమ అథద్ధ్యాయ सांख्ययोगः सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यं उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकश्मलमिदम् विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यं मास्म गमः पार्थ नैतत्त्वय्युपपद्यते पा क्षुद्रं दौर्बल्यम् त्यक्तो तिष्ठपरन्तप अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूज्यर्हवरिसूदन गुरूनः त्वा हि महानुभावान् श्रेयो भोङ्क्तुं भैक्ष्यमपीह लोके अत्वार्धकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतत् कतरन्नो गरीयः यद्वा जये मय दिवानो जयेयुः यानेव हत्वा न जिजीविषामः ते प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहितन्मे शिष्यस्तेऽहं शाधि मान् त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नरुद्धं राज्यं सुराणामपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच हृषीकेशः प्रहसन्निव भारतसेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांशभाषसे गतासूनगताशुंशानुशोचन्ति पण्डिताः न त्वेवाहं जातुनासं न त्वं मे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जर तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तांस्तिक्षस्वभारत यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते न सतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततम् विनाशमव्ययस्यास्य न कश्चित्कर्तुमर्हति अन्तवन्त इमे देहाः नित्यस्योक्ता शरीरणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्वभारत य वेति वेत्ति हन्तारं यश्चैनं मन्यते हतं तौ न विजानीतः नायम् हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं ययेन मजमव्ययं कथं स पुरुषः पार्थ सन्घातयति हन्तिकं वासांसिजीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनन्दहति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः अच्छेद्योयमदाह्योऽयम् अक्लेद्योशोष्य शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातम् नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवन आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चैनमन्यशृणोति श्रुत्वाप्येनं वेदन चैव कश्चित् देहि नित्यमवध्योऽयम् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य नविकम्पितुमर्हसि धर्म्याद्धियुद्धा श्रेयोन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततस्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययम् सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते भयदृणादुपरतं मंस्यं ते त्वा महारथाः येषां च त्वं बहुमतः भूत्वा यास्य शिलाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यम् ततो दुःखतरन्नु हतो वा प्राप्स्यसि स्वर्गम् जित्वा वा तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जया जयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा तेभिहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरुनन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपराः जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्यस्तः निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि योगस्तः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते दूरेणह्यवरं कर्म बुद्धियोगाद्धनञ्जय बुद्ध शरणं कृपण फल हेतव बुद्धियुक्त तस्माद् योगाय युज्यस्व योगः कर्मसु कौशल कर्मजं बुद्धियुक्ता ही फल त्यक्ता मनीषिण जन्मबंध पदं गच्छन्त्यनामयं यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन भुवाचा स्थित प्रज्ञस्य काभाषा समाधीस्थस्य केशव स्थितधी प्रभाशे किं प्रभाशेता किमासीतव्रजेतकिं श्री भगवानुवाचा प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् तुष्टः स्थितप्रज्ञस्य दोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाधीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्ता आसीन मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो पुंसः सङ्गस्तेषु उपजायते सङ्गान् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधाद् भवति सम्मोहः संवोहा, सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशाद्बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चररन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चा भावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृतिभूतानि सा निशा पश्यतु मुनेः आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमां शरति निःस्पृहः निर्ममो निरहङ्कारः सशान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्म निर्वाण मृच्छति ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्याया योगशास्त्रे श्री कृष्ण अर्जुन संवादे सांख्य योगो नाम अद्वितीयोध्ययः प्रति व्यक्ति తన గురించి తనకు బాగా తెలుసు అనుకుంటూ ఉంటాడు కానీ అసలు సిసలైన పరీక్షా సమయం ఎదురైనప్పుడే నీరు కారిపోయి సంకట స్థితిలో పడిపోతాడు ఈ పరిస్థితి ఎవరికి ఎప్పుడు ఏ సమయంలో సంభవిస్తుందో తెలియదు అందుకే భగవంతుడు సార్వకాలిక ప్రయోజనాలను దృష్టిలో పెట్టుకుని ప్రతి ఒక్కరూ ఉద్ధరించబడాలని మనసులో సంకల్పం చేసుకున్నాడు అర్జునుని నెపంగా పెట్టుకుని మంచి చెడుల పోరాటంలో మంచిని గెలిపించాలని రణభూమిలో మరొక అవతారం ఎత్తాడు అదే వాగ్రూపం అదే భగవద్గీత యుగాలు గడిచినా తరాలు మారినా ప్రపంచంలో ఎలాంటి మార్పులు సంభవించినా భగవద్వాణి చెవులలో రింగులు తిరుగుతూనే ఉంటుంది నాలుగుపై నానుతూనే ఉంటుంది హృదయాలలో ప్రకాశిస్తూనే ఉంటుంది పురుషులను స్త్రీలను బాలలను యువకులను వృద్ధులను రాజులను ప్రజలను ఉపాధ్యాయులను శిష్యులను ధనికులను దరిద్రులను విద్యావంతులను విద్యాహీనులను సమస్త విశ్వాన్ని ఉద్ధరించింది ఉద్ధరిస్తూనే ఉంటుంది అదే భగవద్గీత మహత్యం కొంతమంది ఈ భగవద్గీత కొన్ని వయసుల వారికే వయసు మళ్ళిన వారికే సంబంధించింది అనే అపోహలో ఉంటారు అది తప్పు దానిని విడిచిపెట్టండి అర్జునుడు పెళ్లి చేసుకుని వయసులో ఉన్నవాడు సంసారి ఆయన గీతని విని ఉద్ధరించబడ్డాడు కదా గీత వేరు నిత్య జీవితం వేరు కాదని గ్రహించండి మీ వ్యాపారంలో మీ వృత్తిలో మీ పలుకులలో మీ భాషలో మీ సంపాదనలో మీ భోజనంలో ప్రతి చిన్న వ్యవహారంలో కూడా గీత సమ్మిళితమై ఉంటుంది కనుక గీత మిమ్మల్ని ప్రేమించి పాలించి బోధించి శాసించి హితోక్తులను గరిపి మహాపురుషుడుగా తీర్చిదిద్దుతుంది కనుక గీతను తెలుసుకొని మన తలరాతన మార్చుకుందాం తలరాత మార్చుకోవాలంటే భగవద్గీతలో ఏమి ఉందో రేఖామాత్రంగానైనా తెలుసుకుంటూ పారాయణ చెయ్యాలి అందుకే విద్యార్థులను సామాన్య జనులను కూడా మనసులో ఉంచుకొని భగవద్గీతలోని శ్లోకాలను మేము రోజుకొక అధ్యాయం కాడికి పెడుతున్నాము దీనిని మీరు కూడా సద్వినియోగం చేసుకోండి విపులంగా భగవద్గీత రహస్యాలను గ్రహించదలుచుకున్న వారు గీతా ప్రస్తార వ్యాఖ్యానాన్ని వేరుగా అధ్యయనం చేసుకోవచ్చు మేము గీతాపారాయణ యజ్ఞాన్ని చేయించటంలో ఒక రహస్యం ఉంది అర్జునుని జెండాపై మన హనుస్వామి సజీవంగా ఉన్నాడు కదా ఇది ఆయనకు కూడా ఎంతో ప్రియమైనది కదా అందుకే పారాయణ యజ్ఞం అందరం చెయ్యాలి పలుచోట్ల గీతా యజ్ఞం జరిగేలాగా మనం అందరం చేద్దాం ఈ గీతను ప్రతి ఇంటిలో ఉంచుకొని అర్థం తెలుసుకుంటూ పారాయణం చేద్దాం మన జీవితాల్లో ఊహించని మంచి మార్పుని మనమే తెచ్చుకుందాం శ్రీకృష్ణ పరమాత్మ అనుగ్రహం వల్ల పిల్లలు పెద్దలు సమస్త జగత్తు మీద ప్రసరించుగాక మన సమస్యలన్నీ తీరి సుఖశాంతి సంతోషాలు లభించుగాక జై శ్రీకృష్ణ